Namaste, devotees. Guru Brahaspati is the Guru of all gods. Guru Brahaspati's blessing is very important for auspiciousness in life. So, today we are listening to a very powerful Guru Brahaspati mantra. By listening to this mantra, memory power will increase, auspiciousness will enter the life, and prosperity will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्। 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 बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिम्।